सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन महात्मा ध्यानविषये बोधयन् आसीत्। तदा कश्चन शिष्यः अपृच्छत्, ध्यानेन अन्नं वस्त्रं वा न प्राप्यते, एवं स्थिते ध्यानतः किं वा प्रयोजनम् इति। ध्यानावसरे यत् प्रार्थ्येत तत् अवश्यं प्राप्येत, किन्तु भवता मण्डूकेन इव तदेकनिष्ठया ध्यानं करणीयं, गुरुः अवदत्। किं मण्डूकः निष्ठया ध्यानं करोति? सः तु क्षुद्रः जीवी कश्चन। सः ध्यानक्रियां कथं जानीयात्? सः ध्यानक्रियां जानाति उत न इति तु न मुख्यं, किन्तु सः ध्यानं तु करोति श्रद्धया। सः क्षुद्रजीवी इति उक्तं ननु भवता? किं भवान् ततः श्रेष्ठः? एवं तर्हि प्रार्थनया किं भवान् वृष्टिम् आनेतुं शक्नुयात्? वृष्टिः भवति भगवतः कृपया। प्रार्थनया वृष्टिः आनेतुं कथं शक्या? प्रार्थनाविषये ध्यानविषये च अन्तरङ्गे सन्देहः अस्ति भवतः। यस्य अन्तरङ्गे सन्देहः सः न श्रद्धावान्। यः श्रद्धावान् न, सः प्रयोजनं किमपि प्राप्तुं न अर्हेत्। किन्तु मण्डूकाः न एतादृशाः। ते श्रद्धया प्रार्थयन्ते। वृष्टिः आरब्धा चेत् मण्डूकाः रवं कुर्वन्तः यत् सञ्चरन्ति तद् दृष्ट्वा भवान् एवं वदति। वृष्टौ आरभ्यदायां ये सञ्चरन्ति ते मण्डूकाः ततः पूर्वं कुत्र आसन्? आवर्षं भूमेः अन्तः कोशावस्थायां स्थित्वा वृष्टिम् एव ध्यायन्ति ते। तेषाम् अपेक्षां पूरयति निसर्गः। श्रद्धया सहनया च अपेक्षितस्य तत्त्वस्य प्रतीक्षणम् एव ध्यानं नाम। तादृशः स्वभावः अस्मासु स्यात् चेत् वयम् अपि अपेक्षितं प्राप्तुं शक्नुयाम। उदात्तं तत्त्वम् अधिकृत्य ध्यानं करणीयं, तदा अस्माकं जीवनम् अपि उदात्तं भवति इति विवृतवान् महात्मा।